नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य एकादशकथायाः विषये आलोचनां कुर्मः। एतस्याः एकादशकथायाः शीर्षकस्य नाम भवति यथा परहितेन साकं क्रोधः। कस्मिंश्चिदरण्ये एकः विषधरः सर्पः न्यवसत्। स ग्रामस्थ कांश्चन जनान् दशितवान् येन अनेकेषां लोकानाम् अकालमृत्युः सञ्जाताः। जनाः सर्पं मारयितुं प्रयत्नम् अकुर्वन्। सर्पोऽपि स्वप्राणरक्षार्थं जनान् दशितवान् आसीत्। एकदा तद्ग्रामं प्रति कश्चित् सन्यासी समागत्य जनानां क्षमाक्षमविषये अपृच्छत्। सर्वे जनाः सर्पस्य विषये प्रोचुः। महात्मा अपि सर्पविषये प्रागेव अश्रौषीत्। सः गत्वा सर्पमपृच्छत्, त्वं किमर्थं ग्रामस्य निरपराधिनः जनान् दंससि? अनेन दंशनेन तव को लाभः जायते? सर्पः अकथयत्, महाराज अहं किं करवाणि? यदा ते मां मारयितुमागच्छन्ति तदाहं स्वप्राणरक्षार्थं तान् दंशामि। सन्यासी अकथयत्, अद्यारभ्य त्वं कमपि न दंशय। अहं ग्रामवासिन जनान् बोधयिष्यामि। तेपि त्वां न ताडयिष्यन्ति न वा मारयिष्यन्ति। महात्मनः वचने सर्पः सहमतं प्राकटयत्। कतिपयदिनेभ्यः परम् अहम् इत्युक्ते सर्पः एकदा स्वेच्छया अभ्रमं। मामेव दृष्ट्वा केऽपि पुरुषाः किमपि नाकुर्वन्, किन्तु बालाः मामेव कष्टं प्रयच्छन्ति इति सर्पः सन्यासिनमब्रवीत्। अहं कमपि न दंसामि। अस्मात् कारणात् बालकाः मामेव ताडयित्वा क्षतविक्षतं कारितवन्तः। कतिपयदिवसेषु अतीतेषु सत्सु सन्यासी पुनः तमेव ग्रामं प्रत्यागतवान्। जनानां सुखदुःखविषये अपृच्छत्। सर्वे उक्तवन्तः, इदानीं कापि चिन्ता एव नास्ति। सर्पोऽपि कमपि न दंशति इति। तदनु सन्यासी सर्पं प्रति अगच्छत्। सर्पः सन्यासिनम् अपृच्छत्,
महात्मन् भवान् मां संकटे पातितवान् पश्य बालकाः कथं मां ताडितवन्तः इति। महात्मा सर्पं बुद्ध्वा अवोचत् अहं त्वां दंशितुं न्यवारयं किन्तु फः फः इति शब्दं कर्तुं न निवारितवान् खलु। यदि बालकाः त्वदुपरि किमपि निक्षिपन्ति त्वं फः फः इति गर्जिष्यसि। इत्थमुक्त्वा महात्मा ततः निरगमत्। अन्यद्युः यदा बालकाः सर्पं कष्टं दातुम् आगतवन्तः तदा सर्पः स्वफणेन फ फ इति शब्दम् अकरोत्। एतद्दृष्ट्वा बालकाः भीत्या पलायिताः। तस्मादेव दिनात् सर्पं प्रति कोऽपि कष्टं नैव अददात् नीतिशिक्षा। अस्मादेव विषयात् अस्माभिः शिक्ष्यते यत् आवश्यकसमये क्रोधं वयं कुर्मः परन्तु क्रोधोऽयं हितभावनायै स्यात्। यथा नखवर्धने सति कर्त्यते किन्तु समूलं नखं वयं न कर्तयाम तथैव सेवाभावनया क्रोधावश्यकस्थले कर्तुं पार्यते इति। इत्थम् एकादश कथायाः विषये वयम् आलोचनां कृतवन्तः। श्वः द्वादश कथायाः विषये आलोचनां करिष्यामः। धन्यवादाः। नमो नमः।